ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमात्ताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ीरमात्ताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमात्ताण्डेश्वराय नमः ॐ वीरमात्ताण्डेश्वराय नमः ॐ वीरमात्ताण्डेश्वराय नमः ॐ ताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय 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 नमः ॐ ीरमाताण्डेश्वराय नमः ॐ वीरमाताण्डेश्वराय नमः ॐ वीरमात्ताण्डेश्वराय नमः